व्याख्या मुद्रां करसरसिजे पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णा अम्लानश्रीरमृतविशदैरंश विप्लावयन्मां आविर्भूयाद्दनगमहिमा मानसे वागधीशा कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदया सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डाक्टर् राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। अद्य इणोगालुङि इति सूत्रस्य व्याख्यानं महाभाष्यदृष्ट्या पूर्वं प्रारभ्यते। तत्रादौ काशिकायाम् एतस्मिन् सूत्रे कीदृशः विचारः तावदुच्यते। काशिककारः अत्र एतस्य अर्थं प्रतिपादयति, इणः गा इति अयम् आदेशः भवति लुङि परतः। इणगतौ इति धातुः, ते स्थाने ग इति आदेशः भवति लुङ् लकारे परे परतः। यदात्र अगात् तत्र अगाताम् अगुः एव रूपेण तत्र एते तत्र प्रयोगाः सिद्ध्यन्ति। यथा इणगते धातुः तस्मात् लुङ् लकारः तत्र लुङि सति। अत्र पूर्वम् इणोगालुङ् इति सूत्रेण ग इति आदेशः भवति, अनन्तरम् अडागमः भवति लुङ्गस्थाने प्रथमपुरुषैकवचने एकत्वविवक्षायां ति प्रत्ययः इतस्य त्रिणिकारस्य लोपः अ ग त इत्यत्र चिलुङि चिलि इति सूत्रेण अत्र चिलेः लुङिष्यति अगात् इति रूपं निष्पद्यते। एवमेव अत्र एतस्य विचारः लुङ् इति वर्तमाने पुनर्लुङ्ग्रहणम्। यतोहि एतस्मात् सूत्रात् प्राक् तत्र सूत्रं वर्तते लुङ्गिच्च, तु लुङ्गिच्च इति सूत्रादेव अत्र लुङ्गः अनुवृत्तिः स्यात्। इणोगालुङ् इत्यत्र लुङ्ग्रहणं किमर्थम् इति प्रश्नः भवति। अत्र लुङ् इति वर्तमाने पुनः लुङ्ग्रहणम् एतदर्थं वर्तते यत् आत्मेपदस्यान्यतरस्याम् इत्यत्र इत्यस्मात् सूत्रात् अन्यतरस्याम् इत्यस्य आत्मेपदेषु इत्यस्य चापि अनुवृत्तिः स्यात्। तयोः अनुवृत्तिर्न भवेत् इति कृत्वा अथवा तस्य सम्पूर्णसूत्रस्य अनुवृत्तिर्न भवेत् इति कृत्वा अत्र इणोगालु इति सूत्रे लुङ्ग्रहणं कृतं वर्तते। यतोहि यदा अत्र लुङ्ग्रहणं क्रियते तदा सामान्यतया इदं सूत्रं नित्यं गादेशं विदधाति, न तु विकल्पेन, तेन अगात् अगायि भवत इत्येव रूपेण अत्र सिद्ध्यति। अत्र एकं वार्तिकं वार्तिककारेण भाष्ये पठितं वर्तते, अत्र वर्तते इणधिक इति वक्तव्यम्। इक् स्मरणे इति धातुः वर्तते, तत्र तत्र इणगतौ धातुः नित्यम् अधिपूर्वः पूर्वकः भवति। तत्रैव अत्र इणवदिक् इति वक्तव्यम् इति रीत्या इति वार्तिकरीत्या तत्र इक् धातोः स्थाने अपि लुङि परे गा इति आदेशः भवति, तेन अध्यगात् इति रूपं सिद्ध्यति। अध्यगात् अध्यगाताम् अध्यगुः। एवं बहुतः विचारः काशिकाग्रन्थे तस्मिन् सूत्रे समागतः। भाष्यकारः एतत् सूत्रविषये किं व्याख्याति तावत् वयं विचारयामः। अत्र केवलं वार्तिकमेव प्रस्तौति भाष्यकारः, तस्य च व्याख्यानं विदधाति। इण्वदिकः इण्वत् इण्वदिक् इति वक्तव्यम्, इहा यथा स्यात् अध्यगात् अध्यगाताम् अध्यगुः इणोगा इत्येव व्याख्यानं वर्तते। अत्र किमपि अधिकं व्याख्यानं नास्ति। अत्र चेत् एतद् वार्तिकं न स्यात्, तर्हि अत्र इणोगालुङ् इति सूत्रेण अधिपूर्वकात्
इक स्मरणे धातो अत्र ग इति आदेशः न स्यात्। किन्तु अत्र एतद् यद् वार्तिकं वर्तते अधिकः इति तत् न्यूनांश पूरकं वर्तते तेन इण इति इत्यनेन यतो हि इणित्यत्रापि इति अवशिष्यते नकारस्य लोपः भवति एवं इक इत्यत्रापि इति अवशिष्यते अस्मात् हेतोः अत्र इणगतौ इति धातुः अत्र इक स्मरणे इति धातोरपि उपलक्षकं भवति इति कृत्वा तद्ग्रहणार्थमेव अत्र वार्तिककारः इणवधिकः इति वक्तव्यम् एवं रूपेण अत्र वार्तिकं पठितवान्। एवं भूतः विचारः कश्चन अत्र समागतः। अग्रे तत्र पुनः सूत्रं वर्तते णौ गमिरबोधने। णौ गमिरबोधने अत्र किमस्ति, यदा तत्र यः धातुः भवति इक धातुः, तदा यदा णी प्रत्ययः तस्मात् भवति तदा अबोधने अर्थे इकः स्थाने गम इति आदेशः भवति। एतस्मिन् विषये तत्र प्रतिपादे तथा काशिककारणौ परतः इणः अबोधनार्थस्य गमिः आदेशः भवति। अत्र त्रिणी परतः इणगतौ धातुः, तत्र धातुः यदा अबोधनार्थे भवति, अर्थात् तत्र अबोधन नाम तत्र केवलं गमनार्थे भवति, यद्यपि गमनम् अवबोधनमपि भवति प्राप्तिरपि भवति गमनमपि भवति, किन्तु यदा अयं धातुः इणधातुः तत्र बोधन भिन्नार्थे विद्यमानः भवति तदा अणौ परे इणः स्थाने गम इति आदेशः भवति। तेन गमयति गमयतः गमयन्ति इति रूपं चलति। अत्रापि इणवधिकः इति वार्तिकं प्रवर्तते, तेन अत्र इणधातोः तत्र धातुना अत्र इक धातोरपि ग्रहणं भवति, तेन अधिगमयते अधिगमतः अधिगमयन्ति इत्यपि रूपं निष्पद्यते। अबोधने इति किं प्रत्याययति, अत्र इणगतौ धातु अत्र प्रतिपूर्वक आङ्पूर्वक यदा इणगतौ धातु भवति तदा सः तत्र बोधनार्थे भवति, अतैव अत्र बोधनार्थे विद्यमानत्वात् प्रतिपूर्वक इणगतौ धातोः अत्र गमिति आदेशः न भवति णौ गमिरबोधने इति सूत्रेण। तथा अस्माभिः उक्तम् इणवधिकः इति वक्तव्यम् इति वार्तिकम् अत्रापि प्रवर्तते, परतः इक धातोः अपि अत्र गम् इति आदेशः भवति, तेन अधिगमयति अधिगमतः अधिगमयन्ति निष्पद्यते। एवमेव अत्र प्रतिपादयति भाष्यकारोऽपि सन्ति तत्र एतस्मिन् सूत्रे इणवधिकित्येव अधिगमयति अधिगमतः अधिगमयन्ति एव रूपेण अत्र एतस्य व्याख्यानं सञ्जातं वर्तते। अग्रे सूत्रं वर्तते सनिच। एतस्य व्याख्यानं कुर्वन् काशिककारः वक्ति सनि परतः इणः अबोधनार्थस्य गमिः आदेशः भवति। सन् प्रत्ययः यदा इणगतौ इणधातोः यदा सन् प्रत्ययः भवति स च इणधातुः तत्र बोधनार्थे न भवति, तदा तस्य स्थाने गम इति आदेशः भवति। तेन यदा गम स इत्यवस्थायां द्वितीय अभ्यासादिकार्ये इडागमे च कृते सति जिगमिष इति रूपं भवति, तेन जिगमिष्यति जिगमिषतः जिगमिषन्ति एवं रूपेण तत्र इणगतो धातुः रूपं चलति। एवमेव यदा अबोधनार्थे न भवति बोधनार्थे भवति सः, तर्हि अर्थान् प्रतीपिशति एवं रूपेण तस्य प्रयोगः भवति, अर्थात् तत्र गवाय आदेशान् भवति। इणवधिकः इति वक्तव्यम् इति वार्तिकम् अत्रापि प्रवर्तते, तेन अधिपूर्वक इक धातोः अपि स्थाने
सन परतः तथा सन परे अत्र गम इति आदेश भवति तेन अधिजिगमिष्यति अधिजिगमिष्यतः अधिजिगमिष्यन्ति इत्यपि रूपं निष्पद्यते। अग्रे अत्रापि भाष्यकारः तथैव प्रतिपादयति तथा काशिका ग्रन्थे प्रतिपादितं वर्तते अत्र इणवदिकि इत्येव अधिजिगमिष्यति अधिजिगमिष्यतः अधिजिगमिष्यन्ति अर्थात यत् कार्यम् इण धातोः प्रवर्तते ग इति आदेश रूपः गम इति आदेश रूपः तदेव कार्यम् सचैव आदेशः अत्र इकः अपि भवति किन्तु तत्र केवलम् अयमेव प्रतिबन्धः यत्र सः इक धातुः इण धातुः वा तत्र अबोधने अर्थे विद्यमानः स्यात् एवं भूतः विचारः अत्र समागतः। अग्रे तत्र सूत्रं वर्तते गांग लिट् एतस्य व्याख्यानं विददाति काशिकाकारः गांगादेशः भवति ईङः लिट् परतः अर्थात् अत्र ईङ अध्ययने धातु स्थाने गांग इति आदेशः भवति लिट् लकारे परे अधिजगे इति रूपं एतस्य भवति अधिपूर्वक इङ् अध्ययने धातुः अत्र लिट् लकारः लिटस्थाने अत्र त इति आदेशः लिटस्तयोरेसिरेति सूत्रेण अत्र एष इति आदेशः भवति त इत्यस्य स्थाने तेन अधि इ ए इति रूपं निष्पद्यते। गांग लिट् सूत्रेण अत्र इङः गांग इति आदेशः भवति तत्र गा इति अवशिष्यते तेन अधि गा ए इत्यवस्थायां दुत्ताभ्यासाधिकारे कृते सति अधि जगा ए गा घटकस्य आकारस्य लोपे अधि जगे इति रूपं भवति एवं द्विवचने अधि जगाते बहुवचने अधि जगरे इति रूपं निष्पद्यते। अत्र गांगः यत्र ङकारानुबन्धकरणं वर्तते तत् किमर्थम् इति जिज्ञासा भवति तत्र ग्रन्थकारः प्रतिपादयति विशेषणार्थं येन अत्र नितः एव गा ग्रहणं स्यात् अन्यस्य ग्रहणं न भवति तेन किं स्यात् गाङ्गुटादिभ्यः निन्नित्य इत्यत्र अस्यैव ग्रहणं यथा भवति अन्यस्य न भवति। अत्र यद्यपि इत्थं भवितुमर्हति यः इङ् धातुः सः गित् वर्तते तस्यैव स्थाने अत्र गा इति आदेशः भवति तु इङ् निष्ठं यत् ङित्वं तस्यापि अतिदेशः अत्र गा इत्यत्र स्यात् तेन स्वयमेव ङित्वम् अति भवेत् किमर्थम् अत्र ङित् करणम् इति शङ्का कथञ्चित् भवितुमर्हति। एतस्मिन् विषये ग्रन्थकारः प्रतिपादयति नैः स्थाने द्वाने गाङ्गः इति रूपं लभ्यते अस्थानिभावेन तत्र धर्मस्तु भवति किन्तु गांग इति रूपस्य सम्प्राप्तिः न भवितुमर्हति तेन गाङ्गुटादिभ्यः इत्यत्र गांग इति विशेषणस्य स्वरूपं भवितुमर्हति इति कृत्वा अत्र गांग इत्यत्र गीत्करणं वर्तते इत्थं काशिकाकारेण प्रतिपादितम्। एतस्मिन् विषये महान् विचारः प्रकटितः कश्च स विचारः तावत् वयं विचारयामः। गीत करणं किमर्थं प्रथममेव अत्र एवं भूतः प्रश्नः प्रसंजातः अत्र गाङ् इत्यत्र गीत करणं किमर्थम् अयं प्रश्नः तत्र स्थानिभावम् आदाय एव यतोहि अत्र गाङ् अत्र ङकारकरणं गीतार्थं वर्तते तच्च ङित्वं स्थानिभावेन अपि आनयितुं शक्यम् पुनः अत्र किमर्थम् अत्र मकारादेशे तु इङ्गित करणं भवति अनुदात्तिकित आत्मपद इति सूत्रेण अत्र आत्मपद नियमानार्थं तत्तु स्वयमेव स्यात् स्थानिभावेनैव किमर्थम् इङ्गित करणम् इति प्रश्नः। उत्तरं वदति कात्यायनः गाङ्ग्यनुबन्धकरणं विशेषणार्थम् गाङ्गि अर्थ गाङ्गि इति आदेशे यद् अनुबन्धकरणं वर्तते तत्र विशेषणार्थं वर्तते
को विशेषणेन अर्थः अर्थात विशेषण विशेषणत्वेन स्वीकारे तस्य प्रयोजनं कुत्र भवति उच्यते गाकुटादिभ्यो णिन्नित् ङित् अत्र भवति अत्र गाकुटादिभ्यः इति यदा उच्यते तर्हि इणादेशस्यापि गा इत्यस्य ग्रहणं स्यात् अथ च गां लिट् इति सूत्रेण विहितस्य गादेश ग्रहणं न स्यात् अस्माद्धेतुः अत्र व्युत्करणं क्रियते तेन इङादेशस्यैव गाङ्गग्रहणं भवति इणादेशस्य गा इत्यस्य ग्रहणं न भवति इति अयं लाभः भवति अनेन इति एतस्य तात्पर्यम् अत्र एतस्मिन् विषये कैयटः किञ्चित् वदति ततश्च अगासातां ग्रामौ देवदत्तेन इत्यत्र ङित्वात् इत्त्वप्रसङ्गः अत्र इत्त्वप्रसङ्गस्य गाङ्गुटादिभ्यः इति तु उच्यमाने अस्यैव ग्रहणं भवति न तु गाङ्गतौ इत्यस्य गाङ्गुटा इत्यत्र गाङ्गतौ इति धातोः ग्रहणं भवति अपि गाङ्गादेशस्य इङः एव ग्रहणं भवति इति एतत् प्रयोजनं वर्तते अत्र अत्र एतद् ङकारस्य आत्मपद्विधौ चरितार्थत्वात् आदेशेन अनन्यार्थ ङकारेण तुल्यता भावात् तुल्यता न भवितुम् अर्हति एतदर्थम् अत्र विशेषणार्थं ङित्करणं गाङ् इत्यत्र वर्तते अत्र कश्चन अन्योऽपि जनः भिन्नतया समाधानं प्रस्तौति ज्ञापकं वा सानुबन्धकस्य आदेशवचनम् इति कार्याभावस्य अथवा एतद् ज्ञापति आचार्यः सानुबन्धकस्य आदेशे इति कार्यं न भवति सानुबन्धकस्य यः आदेशः तत्र इति कार्यं न भवति सानुबन्धकस्य अत्र षष्ठ्याः उच्चारणं वर्तते तत्र अकृतायाम् एव इति संज्ञायाम् अयम् आदेशः प्रवर्तते कृतायां वा इति संज्ञायां तन्निबन्धानि कार्याणि न प्रवर्तते इति ज्ञापनार्थम् अत्र ङकारोच्चारणम् इति कैयटः व्याख्यातवान् एतस्मिन् विषये अत्र पुनः अपि कश्चन प्रश्नः भवति यत् अत्र एतद् ज्ञापनं दत्तं सानुबन्धकस्य आदेशे इति कार्यं न भवति तर्हि एतस्य ज्ञापनस्य प्रयोजनं किं वर्तते किमेतस्य ज्ञापने प्रयोजनं भाष्यकारः किञ्चित् एतस्मिन् विषये कथयेत् ततः पूर्वमेव कात्यायनः एतस्य विषये कथयति प्रयोजनं चाक्षिङ्गः ख्याय चक्षिङ्गः ख्याय प्रयोजनं चख्यौ ख्यास्यति ङित इत्यात्मने पदं नित्यं न भवति ङित इत्यात्मने पदं नित्यं न भवति अत्र चक्षिङ्गः ख्याय प्रयोजनं वर्तते तेन चख्यौ इति रूपं भवति ख्यास्यति इति रूपं भवति अत्र ङितकरणात् ङितः इत्यात्मने पदं नित्यं न भवति अस्माद्धेतुः तत्र इत्थं चक्षेति ङित्करणम् अत्र वर्तते ख्याय ख्यायादेशस्य प्रयोजनं वर्तते अग्रे एतस्य विषये भाष्यकारः वार्तिककारः कथयति लटशत्रिशानचौ लटशत्रिशानचौ प्रयोजनम् लटस्थाने लटशत्रिशानचौ प्रथमासमानाधिकरणे इति सूत्रेण लटस्थाने शत्रु इति प्रत्ययः शानचित् प्रत्ययः भवतः तत्र प्रयोजनवत्तेन पचमानः यजमानः इति सिद्ध्यति अत्र आत्मेपदविषये शानस् प्रत्ययः भवति तेन यज् पचधातोः पचधातुः उभयपदि भवति एवमेव यज् धातोः अत्र यदा शानस् प्रत्ययः भवति तदा टित् पदानां टेरे इति सूत्रेण अत्र एत्त्वं न भवति अत्र सूत्रे सह निर्दर्शत्वात् अत्रापि सहोपादानम् तेन शानजीव आत्मपदत्व पदत्वमपि स्यात् तेन अत्र एत्त्वं स्यात् इति एतस्य प्रयोजनं द्वितीयं प्रयोजनं वर्तते युवोरनाकौ अत्र यु स्थाने
भू इत्यस्य स्थाने च तत्र क्रमशः अन इति अक इति च आदेशो भवतः। यथा नन्दयति इति नन्दनः, अतः टुनति समृद्धौ धातोः अत्र ल्यु प्रत्ययः भवति। ल्यु इत्यत्र यु इति अवशिष्यते, तत्स्थाने अन इति आदेशः भवति। नञ् धातु यतो हि इदित् वर्धयेत्, अतः अत्र नुम् भवति, तेन नन्दनः इति प्रयोगः जायते। एवं करोति इति कारकः क्रीधातोः लवुल् त्रिचौ इति सूत्रेण लवुल् प्रत्यये कृते सति। अत्र कारकः इति रूपं निष्पत्यते। स्त्रीत्वविवक्षायां टापि सति नन्दना कारिका इति भवति। अत्र उगितं मत्वा, अत्र उगितस्य सूत्रेण ङीप् नुम् प्रत्ययस्य नुम् आदेशस्य च अत्र आदेशः किं नाम आगमस्य च अत्र प्रवृत्तिर्न भवति। अत्र एव रूपेण अत्र प्रतिपादितम्। एतस्मिन् विषये कैयटः किञ्चित् वक्ति, सः कथयति भुज संशुयुर् संशुयुर्नायु प्रभृति शु आदेश निवारणाय अनुनासिको अनुनासिकोकारानुबन्धौ युवु सूत्रे निर्दिष्ट। युवु इति तत्र अनुनासिको उकारानुबन्धौ अत्र वर्तते, यतोहि अत्र यु इति प्रत्ययः भवति, ल्यु इति रवुल् इति वु इति भवति, तत्र तु उकारत्वं न, तत्र उकारस्य तत्र उक इत्यस्य संज्ञा नास्ति कुत्र, उगितत्वं कथं स्यात्, उगितत्वस्य ङीपस्य ङीपः प्राप्ति कथं स्यात्। एतस्मिन् विषये प्रतिपादयति यत्र भुज्यूषं युरुणायुर्प्रभृतिषु आदेशनिवारणाय अनुनासिकौ अनुनासिको अनुनासिकोकारानुबन्धौ युवे युवु इति सूत्रे निर्दिष्टौ। अतः तत्र ह्रस्व उकारः यः वर्तते सः अत्र इत्सङ्गकः भवति। ल्युडिन्याचः अत्र ल्यु इत्यत्रापि रघु त्रिचौत्र रघु उकार इति स्थाने, तेन अत्र उगतित्वं भवति, तथा एतेषां प्राप्ति अत्र भवितुमर्हति। तत्रादेशप्रवृत्तौ एतस्मात् ज्ञापकात् उगतकार्यस्य अप्रवृत्तिः इति ङीप् नुमो नुमोः अभावः। उगितश्चित्रेण ङीप् न भवति, एवं नुम् कार्यमपि न भवति उगितश्चित् उगित्यां सर्वस्थाने च अधातो इति सूत्रेण। इत्थम् अत्र विचारः कश्चन भवति। अग्रे तत्र वार्तिकं भवति मेश्च ननुबन्धकस्यां वचनम्, मेश्च अननुबन्धकस्य अं वक्तव्यम्। यदा मी अननुबन्धकः भवति तस्य स्थाने आम् इति वक्तव्यः। अचिनवम् असुनवम् अकरवम् अत्र मिपः तस्य वां तां तं ताम इति सूत्रेण अम् इति आदेशः भवति। अत्र किं कः विचारः अत्र वर्तते तस्य तां तेन मीयग्रहणम् अपनीय मी ग्रहणं कर्तव्यम् इति सानुबन्धकस्य मी इत्यस्य ग्रहणं भवति, मी इत्यस्य ग्रहणं भवति, तेन किं स्यात्, तेन सानुबन्धः स्थाने न भवति। यदा सानुबन्धः स्थाने न भवति तर्हि पित् कार्यं प्रवर्तते, पित् सम्बन्धि कार्यं भवति। यदा पित् कार्यं सम्भवति तर्हि ङित्वा वा तत्र गुणः भवति। माहि स्म चिनवम् इति अनुदात्तत्वं जायते। इत्थम् अत्र विचारः आयाति। एतस्मिन् विषये भाष्यकारः कथयति अत्यल्पम् इति उच्यते मेरिति, मे इति कथनम् अत्यल्पं वर्तते। तिप् सिप् मिपाम् इति वक्तव्यम्, एतेषां समेषामपि ग्रहणे तिप् सिप् मिपाम् इति वक्तव्यम्। तेन किं स्यात्, इहापि यथा स्यात् वेद वेत् वेद इत्यत्र तिप् प्रत्ययः स्थाने ळल् इति आदेशः भवति, वेत् इत्यत्र मिप् प्रत्ययः सिप् प्रत्ययः स्थाने थ इति आदेशः भवति, तेन वेद वेत् अनयोरपि ग्रहणं यथा स्यात्, एवं रूपेण अत्र वक्तव्यम्। एतस्मिन् विषये तत्र कश्चन नूतनः विचारः भवति। तत्र भाष्यकारः कथयति यत् ज्ञापनम् एतत् वर्तते सानुबन्धकस्य आदेश इति कार्यं न भवति इति, एवं रूपेण ज्ञापकम्
अस्य ज्ञापकस्य संति दोषा अत्र अनेके दोषा भवन्ति संति प्रयोजनानि प्रयोजनानि विवर्तन्ते तत्र प्रश्नः भवति दोषः समः भूयांसो वा एतस्य विषये ये दोषाः सन्ति ते दोषाः एवं तत्र तेषां प्रयोजनम् उभयोः समत्वं वर्तते संख्याकत्वं वर्तते अथवा दोषाः भूयांसः सन्ति तस्मान् नार्थः ज्ञापकेन अतः अत्र ज्ञापनस्य आवश्यकता कथं यानि प्रयोजनानि एतस्य प्रयोजनानि कानि सन्ति कथं भूतानि सन्ति प्रयोजनानि उच्यते नैतानि सन्ति ये तावत् चक्षुषा ख्यायो चक्षुषा ख्याय इति विषये यत् प्रयोजनं पूर्वोक्तम् आसीत् प्रयोजनं चक्षुषा ख्याय इति तत् प्रयोजनं नास्ति कथम् ये तावत् चक्षुषा ख्याय इति चक्षुषाख्याय इति आदेशः भवति अत्र इत् करण सामर्थ्यादेव विकल्पेन अत्र आत्मपदस्य नियमनं भविष्यति तत्र इत् करणस्य आवश्यकता नास्ति लटाशत्रिसानजौ इति विषये यत् उक्तं लटाशत्रिसानौ इति प्रकृतानाम् आत्मपदानां टेरेत्वं भवति इति भवता उक्तम् एवमेव योर्नाकौ इति विषये यत्र उक्तं वर्तते तत्र लटाशत्रिसानजौ इति विषये भाष्यकारः कथयति वक्षति अग्रे तत्र कथनं भविष्यति प्रकृतानाम् आत्मनां टेरेत्वं भवति अर्थात् यत्र साक्षात् लटः अस्थाने इति वादयः भवन्ति येषाम् आत्मप्रसङ्गः भवति तत्रैव टेरेत्वं भवति शत्रुशानुजो तथा न भवतः अतः तत्र टेरेत्वं न भवति योर्नाकु इति विषयेऽपि तत्र कथयति भाष्यकारः योर्नाकु इति वक्षत्ये सिद्धं तु युवोः अनुनासिकत्व अत्र युवु इति अनुनासिकत्वं वर्तते अनुनासिकत्वात् तत्र तथा न भवति अर्थात् उगित्वं नास्ति उकार विशिष्टस्य स्थानित्वं वर्तते तो अनुदा अनुनासिक अनुनासिक यणोरेव आदेशः नान्ययो ततस्य स्थानिनोरेव उगित्वं नास्ति स्थानिना तत्र उगित्वं नास्ति इति कृत्वा अत्र तस्य प्रवृत्तिरेव भवति तस्य तथा उल्लेखः न कर्तुं शक्यते इत्थम् अत्र विचारः सञ्जातः अग्रे तत्र सूत्रं वर्तते तत्र चक्षुषा ख्याय पूर्वम् अत्र एतस्मिन् विषये कीदृशः विचारः आयातः तत्र काशिकाग्रन्थे तावद् विचार्यते अनन्तरं भाष्यविषयिणी या चर्चा सा भविष्यति चक्षुषाख्याय इति सूत्रस्य विषये अत्र काशिकाकारः कथयति चक्षुषाख्यायादेशो भवति आर्धातुके अर्थात् आर्धातुके आर्धातुकसंज्ञके प्रत्यये परे चक्षुषास्थाने ख्याय इति आदेशः भवति यथा आख्याता आख्यातु अत्र आङ्पूर्वक चक्षुधातुः अत्र त्रिच् प्रत्ययः तेन त्रिच् इति आर्धातुकसंज्ञके त्रिच् इति परे अत्र चक्षुषास्थाने ख्याय ख्याय इति आदेशः भवति न आख्याता भवति एवं तून् प्रत्यये परे अपि ख्यायादेशस्य सत्त्वात् आख्यातुरूपं भवति तव्यत्प्रदेये आख्यातव्यम् इति अत्र स्थानिभावे नित्यम् आत्मपदं न भवति कथं यकारानुबन्धकरणसामर्थ्यात् यकारानुबन्धकरणसामर्थ्यात् अत्र नित्यम् आत्मपदं विकल्पेन भवति तेन आख्यास्यति इति भवति आख्यास्यते इत्येव भवति अक्षारप्ययमादेशः इष्यते यथा ख्या इति तत्र क्षाय इत्यपि आदेशः भवति अत्रपि कथनं वर्तते तेन आक्षाता आक्षातुम् आक्षातव्यम् इत्यपि रूपं निष्पद्यते इत्यपि विचारः भाष्येऽपि भवति अत्र उच्यते वर्जने प्रतिषेधः वक्तव्यः वर्जने तत्र वर्जने अर्थे यदा भवति तदा तत्र ख्यायादेशः न भवति दुर्जनाः सञ्चक्ष्याः अत्र ख्यायादेशः न भवति वर्जनीया इत्यर्थः असनयोश्च प्रतिषेधो वक्तव्यः यदा तत्र भोजनार्थे भवति तदा प्रतिषेधः भवति
नृतक्षा राक्षसाः नरं भक्षयन्ति इत्यर्थः राक्षसः नृतक्षा राक्षसः अत्रापि ख्यादेशः भवति हिंसार्थ अत्र धातु अनेखल्वपि अतः यत्र ल्यु प्रत्ययः तत्रापि न भवति यथा विचक्षणः पण्डितः अत्रापि निषेधः भवति बहुलं संज्ञा छन्दसोरिति वक्तव्यम् अर्थात संज्ञा विषय छंदसः विषय बाहुल्येन तत्र तत्र चक्षिगा ख्यायादेशस्य प्रत्यवोति अन्न बधक गायत्र विचक्षणा जिराद्यर्थम् तत्र अन्न बधक गायत्र विचक्षणा विचक्षण अजिराद्यर्थम् एतद् वक्तव्यम् एवं रूपेण अत्र एतस्यापि वार्तिकस्य प्रयोजनम् एतस्य विषये अत्र दत्तम् अत्र भाष्य कीदृशा विचार तावत् विचारयामः किमयं कषादु आहुषित ख्याति पूर्वम् अयमेव प्रश्नः भवति यत् ख्याय इति आदेशः भवति चक्षिगास्थाने रक्षाय इति रूपेण कषादि भवति अथवा ख्यादि ख्या इति रूपेणैव भवति किमत्र मुख्यं स्वरूपं वर्तते तस्य एतस्य विषये वार्तिककारः कथयति चक्षिङ्गः कषाय ख्यायौ चक्षिङ्गः कषाय ख्याय इति कषादि ख्यादिश्च अर्थात् क्षाय इत्यपि आदेशः भवति ख्याय इत्यपि आदेशः भवति अथवा खषादिर्भविष्यति अथवा क्षाय इति भवति एवं रूपेण अयम् आदेशः प्रवर्तते इत्यपि कश्चन तत्र सिद्धान्तः कस्यचित् वर्तते तो अनया रीत्या अत्र सिद्धान्तत्रयम् उपस्थितं भवति प्रथमं ख्यायः खसा तत् ख्यादिः अत्र कषादि अर्थात् क्षाय इति अपरा क्षाय इति खकारादि क्षाय इति अति अत्र प्रश्नः भवति एते सिद्धान्ताः केषां वर्तन्ते कथं ते एतेषां विषये प्रतिपादयन्ति इति कश्चन प्रश्नः उदेति अतः एव केन इदानीं कषादिर्भवति अर्थात् कस्य मतेन कषादि अर्थात् कषाय इति आदेशः भवति उच्यते अत्र कषादिः अत्र केनापि सिद्धान्तेन न भवति कषाय इत्यवस्थायां यदा चर्त्वं भवति चर्त्वेन अत्र ककारः भवति तेन क्षाय इति भवति तर्हि तर्हि ख्यादि कथं भवति उच्यते अत्र वस्तुतः क्षाय इति रूपं वर्तते तत्र षकारस्य यकारः आदेशः भवति विकल्पेन यदा षकारस्य यकारः भवति तर्हि ख्याय इति भवति यदा न भवति तर्हि क्षाय इति भवति यदा चर्तुं भवति क्षाय इति भवति एवं रूपेण रूपत्रयं सञ्जायते ख्यादि कथम् असिद्धेशस्य यवचनं विभाषा असिद्धेशस्य विभाषा यत्त्वं वक्तव्यं विकल्पेन तत्र यत्त्वं भवति एतस्मिन् विषये असिद्धत्वं कथम् इति विचारम् आदाय अत्र कैयटः प्रतिपादयति पूर्वत्रासिद्धिम् इत्यणत्वविधानानन्तरं शशयत्वं विभाषा वक्तव्यम् अत्र णत्वविधानानन्तरं यदा णत्वविधानं भवति नकारस्य अनन्तरं शशयत्वस्यापि विकल्पेन प्रवृत्तिर्भवति तत्र यत्वस्य पूर्वात् सिद्धत्वात् तन्निमित्तं कार्यं न प्रवर्तते यत्वस्य पूर्वत्र सिद्धत्वात् अर्थात् पूर्वत्र सिद्धमिति न सिद्धत्वात् तन्निमित्तकं यत्किमपि कार्यं वर्तते तस्य प्रवृत्तिर्न भवति षकारनिमित्तकं च यत् कार्यं तत्र प्रवर्तते चर्ते च कर्तव्ये यत्त्वं सिद्धं तत् प्रश्नः भवति चर्तस्य कर्तव्ये कथं तत्र यत्त्वं सिद्धं भवति तदा उच्यते चर्ते कर्तव्ये यत्त्वं सिद्धं भवति कस्य चर्त्वाभावात् आख्याते आख्यात इत्यादि सिद्ध्यते किन्तु ख इत्यस्य चर्त्वं न भवति सायने कस्य चर्त्वाभावात् आख्याते इत्यादि सिद्ध्यति आख्यातम् आख्याति इत्यादि रूपेण एते प्रयोगाः सिद्ध्यन्ते प्रश्नः भवति किं प्रयोजनम् उच्यते प्रयोजनं सौ प्रक्रिया
खेवूय विधि सौप्रख्य इति यो पथ लक्षण भूय विधिर न भवती अत्र भूय न भवती सौप्रखीय इति वृद्धाच्छ इति छ भवति अतः अत्र प्रयोजनम सौप्रख्य सौप्रख्ये सौप्रख्ये भूय विधि अग्रे तत्र उच्यते निष्ठानत्वम् आख्याते आख्याते निष्ठानत्वम् अभवत् अन्यथा आख्यान इति स्यात् अत्र तकारस्य निष्ठानत्वे कृते सति अपि च रुविधि पुंख्याने पुंख्यानम् इति रुविधिर् न भवति कुमाखञ्यम् परे इति सूत्रेण येन पुंख्यान भवति पुंस्ख्यानम् इति स्यात् तो पुंख्यानमिति रुविधिर्न भवति पुमयाखर इति सूत्रेण अणत्वं पर्याख्याने पर्याख्याने इत्यत्र अणत्वं न भवति कदम अर्थात तत्र यकारस्य व्यवधानं मत्वा यानि कार्याणि तत्र भवितव्यं तानि भवितव्यानि तानि न भवन्ति इत्यर्थ पर्याख्याने इति अणत्वं न भवति यकारस्य असिद्धत्वात् पुंख्यानम् इत्यत्र यकारस्य असिद्धत्वात् तत्र पुमखञ्यम् परिति सूत्रेण अत्र रूण विधिर्न भवति ख्या प्रकथन इत्यादपि परस्य लुब्योग प्रत्याख्यानात् इति उक्तं वर्तते संस्थानत्वं नमः ख्यात्रे नमः ख्यात्र इत्यतः संस्थानत्वम् अनुभवति संस्थान अर्थात जिह्वामूली इत्यादि को अनुभवति अत्र संस्थान इति जिह्वामूलीयस्य पूर्वाचार्याणां संज्ञा वर्तते किंतु क्षर परे विसर्जनीय इति सूत्रम तत्र प्रवर्तते अग्रे उच्यते वर्जने प्रतिषेध वर्जने प्रतिषेध वक्तव्य अवसंचक्षाः परिसंचक्षाः अत्रापि इति वार्तिकं वर्तते असनयोश्च प्रतिषेधो वक्तव्यः यदा तत्र असने अर्थे वर्तते तदापि तत्र प्रतिषेध वक्तव्य अर्थात ख्यादेशानुभवति निरचक्षारक्षः विचक्षणः उभयत्र अत्र ख्या धातुः अत्र प्रकथनार्थे विद्यमानः असने अर्थे विद्यमानो विद्यते अस्माद् हेतुः अत्र न भवति बहुलं तणि अर्थात बहुलं तणि इति वक्तव्यम् तो तणि विषये तत्र बहुलं वक्तव्यं तत्र प्रश्नः भवति तणि इत्यस्य कः अर्थः उच्यते तणि इत्यनेन संज्ञा छन्दसो ग्रहणं भवति संज्ञा ग्रहणं भवति छन्दसः ग्रहणं भवति तो बहुलं तणि इति वक्तं किमिदं तणि इति संज्ञा छन्दसोर् बहुलं छन्दसोर् ग्रहणं संज्ञा छन्दसोर् ग्रहणं किं प्रयोजनम् अन्न बधक गात्र विचक्षणा जिराद्यर्थम् अन्नम् अत्ति इति अन्नम् अत्र धातुक्ता प्रत्यत्र तत्र घस इति आदेशः न भवति वधकम् अत्र हन धातु हन्ति इति वधकः अत्र हन धातोः अत्र डबुल् प्रत्यय कृते सति अत्र बधादेशः प्रवर्तते तस्य बाधा न भवति गात्रं पश्य अत्र गात्रम् अत्र औणादिक् अत्र स्ट्रिन् प्रत्यय कृते सति तत्र इण गतो धातोः अत्र स्ट्रिन् प्रत्यय भवति गा इति आदेशः भवति गात्रम् इति सिद्ध्यति विचक्षणः इत्यत्र अत्र ख्यायादेशः न भवति ख्या धातुः एवम् अजिरे इति अजिर् इत्यस्य सिद्धिर्भवति अत्र अज धातुः वर्तते तो अजिर्व्यघको इति सूत्रेण अत्र वीति आदेशः कर्तव्य सह न भवति अजिर् शिशिरेति निपातनम् अनपेक्ष एतदुक्तं वर्तते यद्यपि अजिर् शिशिर् इत्यत्र अजिर् शिशिर् इति निपातनं भव वर्तते किन्तु तयोः तं निपातनम् अनपेक्षेव एतत् कथनं वर्तते एवं रीत्या अत्र भूयान् विचारः अत्र समागतः यतोहि अजिर्व्यघको इति सूत्रं वर्तते तत्रापि कश्चन नूतनः विचारः वर्तते यः अल्पीयसा कालेन सम्यक्तया तत्सूत्रं व्याख्यातुं न्योज्यते न युज्यते इति कृत्वा त्रयविरम्यते सर्वेभ्यो नमः जयतु संस्कृतं।
जयतु भारतम्।